भवतां समेषां पुनरेकवारं पदपाठ अध्ययनक्रमे। प्रियछात्राः, गते पाठे वयं स्वराणां विषये ज्ञानं लब्धवन्तः। तत्र स्वराः त्रिविधाः भवन्ति: उदात्तः, अनुदात्तः, स्वरितश्चेति। मुख्यतया तत्रापि यः स्वरितस्वरः सः द्विविधः मुख्यतया भवति, प्रधानतया भवति। जात्यस्वरितः, सन्धिजस्वरितः। एतेषां स्वराणां ज्ञानानन्तरं प्रगृह्यसंज्ञा कुत्र भवति, एवं यत्र प्रगृह्यसंज्ञा भवति तत्र कुत्र इति करणं भवेत्, कुत्र न भवेत् इति एतत् सर्वं गते पाठे भवता अधीतम्। सम्प्रति अस्मिन् पाठे अवग्रहाणां विधानं कुत्र भवति इत्यस्य ज्ञानं क्रियते। तदनन्तरं केचन मन्त्राः अभ्यासार्थं वर्तन्ते, तेषां विषयेपि वयं ज्ञानं कुर्मः। तर्हि पठामस्तावत् अमुं पाठं। तत्र आदौ वर्तते अवग्रहविधानम्। अवग्रहः चिह्नरूपं भवति। आङ्ग्लभाषायां यत् एस् प्रदर्श्यते, लिख्यते, चिह्नं वर्तते, तद्वदेव संस्कृते अवग्रहस्य चिह्नं भवति। कुत्र कुत्र इदं चिह्नं स्थापनीयं, कुत्र न स्थापनीयम् इति मनसि जिज्ञासा जायते एव। तर्हि तद्विषये उक्तमस्ति, यथा सन्धीयमानानाम् एकीभाववतां स्वरः उपदिष्टस्तथा विद्यात् अक्षराणाम् अवग्रहे। ऋक्प्रातिशाख्ये तृतीये पटले 24 कारिका इयं वर्तते। अस्यां कारिकायाम् अवग्रहस्य विधानं कुत्र कुत्र स्यात् इति निर्दिष्टं। तत्र लिखितमस्ति यत् अवग्रहस्य स्वरूपं सर्वप्रथमं ज्ञातव्यं। पदपाठे अवग्रहचिह्नं दीयते, तदेतत् चिह्नं सन्धिस्थलेषु दीयते। अत एव लिखितमस्ति सन्धीयमानानाम् एकीभाववतां स्वरः। यत्र एकीभावः स्यात्, सन्धिः स्यात्, तत्र अवग्रहस्य चिह्नं दीयते। सन्धिविषये विशिष्टतया तु अस्माभिः अग्रिमे पाठे अध्येष्यते, परन्तु सम्प्रति मुख्यतया वदामि, यत्र सन्धिः भवति असौ सन्धिः चतुर्विधः भवति, अथवा एवं वक्तुं शक्यते यत् चतुर्षु परिस्थितिषु सन्धिः प्रवर्तते। कदा कदा अथवा कुत्र कुत्र, तर्हि द्वयोः स्वरयोः मध्ये सन्धिः भवति, अथवा द्वयोः व्यञ्जनयोर्मध्येपि सन्धिः भवति, अथवा व्यञ्जनस्वरयोः मध्ये, किं वा स्वरव्यञ्जनयोश्च सन्धिः प्रवर्तते। तर्हि यत्र यत्र सन्धिः स्यात् तत्र अवग्रहस्य चिह्नं देयम्। तत्र स्वरयोः पदान्तात् पदादिभिः सन्धिः भवति। पदान्तात् पदादिभिः सन्धिः भवति इत्यस्य कः अर्थः? यदि स्वरयोः मध्ये सन्धिः भवितव्यः तर्हि तत्र एकः स्वरः पदान्ते भवति, अर्थात् पदान्त्यः स्वरः भवति। अपरः यः स्वरः भवति सः अन्य इतरपदस्य आदौ तिष्ठति। अत एव उक्तं पदान्तात् अपदादिभिः। पदान्त्यः स्वरः अथ च पदाद्यः स्वरः, उभयोः मध्ये सन्धिः प्रवर्तते। यथा एकम् उदाहरणं पश्यामः, उषः उषः, अत्र सन्धिः वर्तते। तत्र प्रश्लेषसन्धिं विहाय, प्रश्लेषसन्धिम् अर्थात् दीर्घसन्धिं, लौकिकव्याकरणे यः दीर्घसन्धिः वर्तते सैव वैदिकव्याकरणे प्रश्लेषसन्धिनाम्ना अभिधीयते। तर्हि प्रश्लेषसन्धिं विहाय यदा एकीभावः भवति तदा यथा एकीभावे स्वरः तथा पदे सावग्रहेऽपि, अर्थात् अभिनिहितसन्धौ, अभिनिहित अर्थात् पूर्वरूपसन्धिः, पूर्वरूपसन्धिः लौकिकव्याकरणे उच्यते, सैव सन्धिः वैदिकव्याकरणे अभिनिहित इति नाम्ना व्यवहृता अस्ति। तर्हि अभिनिहितसन्धौ एवं च क्षैप्रसन्धौ, क्षैप्रसन्धिः अर्थात् यणसन्धिः। तर्हि अभिनिहितसन्धौ अर्थात् पूर्वरूपसन्धौ एवं यणसन्धौ च एवं च समस्तपदे एवं धातुपसर्गयोः अवग्रहेण पदपाठं विदध्यात्। यथा सन्धौ पूर्वं मया उदाहरणमुक्तं, व्यञ्जनस्वरयोः उदाहरणमस्ति उषः उषः, एवमेव द्वयोः स्वरयोः उदाहरणं नावा इव,
अत्र द्वौ स्वरौ पदान्ते वकारोत्तर अकारः अथ च अपरे पदे आदौ इकारः, तर्हि पदाद्ययोः आकार इकारयोर्मध्ये अत्र सन्धिः अभवत् इति द्वयोः स्वरयोः सन्धिः। अत्र एकीभावः अभवत्, अतः एव अत्र अवग्रहः, नावा अवग्रहः इव। एवमेव गुणपतिं द्वयोः व्यञ्जनयोः मध्ये, अत्र तु समासे वस्तुतः वर्तते, यतो हि गुणानां पतिः गुणपतिः, तं गुणपतिं, तर्हि समासेपि भवति अवग्रहः, अतः अत्रापि स्थापितः। एवमेव गोपते सर्वाणि पदानि विसन्धीनि भवन्ति पदपाठे, अत एव प्रतृन्नम् इति उच्यते। समस्तपदे पदयोः पदानां वा मध्ये अवग्रहचिह्नं भवति, न तु समासविग्रहः। समासविग्रहः न क्रियते, प्रत्युत तत्र मध्ये अवग्रहचिह्नं स्थाप्यते। किन्तु समासेपि सर्वत्र अवग्रहस्य प्रवृत्तिः न भवति। कुत्र न भवति तर्हि उच्यते द्वन्द्वे नयसमासे च अवग्रहः न भवति, अतः उक्तं द्वन्द्वे नयसमासे च न अवगृह्यते। सोपसर्गपदे अवग्रहः भवति। सोपसर्गपदे अर्थात् उपसर्गपदयोर्मध्ये यत्र उपसर्गः अस्ति तदनन्तरं किमपि पदं स्यात्, तर्हि तत्र अवग्रहः अवश्यमेव स्थापनीयः। तदतिरिच्य यदा ह्रस्वन्तप्रातिपदिकं स्यात्, तर्हि ह्रस्वन्तप्रातिपदिकात् अनन्तरं भ्यां भिस् नाम सु विभक्तौ प्रातिपदिकप्रत्ययोर्मध्ये अवग्रहः भवति। ह्रस्वेपि प्रातिपदिके आर्षप्रयोगे यदि दीर्घत्वं भवति तदा नावगृह्यते। अत्र पश्यन्तु, इतः पूर्वम् अस्माभिः किमुक्तं, ह्रस्वन्तपदानन्तरं यदि भ्यां भिस् इति प्रत्ययौ इति एते प्रत्ययाः स्युः तर्हि अवग्रहविधानं भवति। किन्तु अत्र किम् उच्यते, यत् प्रातिपदिकः स्यान्नाम, किन्तु असौ यदि प्रातिपदिकः आर्षप्रयोगे यदि अत्र दीर्घत्वं स्यात् तर्हि तत्र अवग्रहः न प्रयुज्यते। यथा कर्णेभिः, भद्रं कर्णेभिः शृणुयाम देव, अत्र कर्णेभिः इत्यत्र अवग्रहः न स्थाप्यते, यतो हि ह्रस्वन्तप्रातिपदिकस्य दीर्घत्वम् अत्र आर्षप्रयोगेन सिद्ध्यति। एवमेव सप्तमी बहुवचने सुपि यदा सुप्रत्ययः आगच्छति तर्हि सुपि प्रत्यये परे सति प्रातिपदिकप्रत्ययोर्मध्ये पुनः अवग्रहः स्थाप्यते, अवग्रहस्य प्रवृत्तिः भवति। किन्तु मूर्धन्यस्य सुपि प्रत्ययस्य तत्र प्रयोगः अस्ति चेत् तत्र अवग्रहः न भवति। तदतिरिच्य तरप् तमप् प्रत्ययोः प्रयोगेपि अवग्रहः स्यात्। एवञ्च सोपसर्गे सर्वानुदात्ते, सोपसर्गे सोदात्ते, उपसर्गसहितं यदि सर्वेपि स्वराः अनुदात्ताः स्युः अथवा उपसर्गसहितं पदं स्यात् तादृशम्, अथवा उदात्तस्वरेण युक्तं उपसर्गसहितं पदं स्यात्, तत्रापि अवग्रहस्य प्रवृत्तिः भवति। एवञ्च क्रियापदे उपसर्गात् परम् अवग्रहः भवति। यथा वि पश्यति, अत्र वि इति उपसर्गः, तदनन्तरं पश्यति, तर्हि अत्र क्रियापदं किमस्ति, पश्यति, तर्हि उभयोर्मध्ये अवग्रहस्य प्रवृत्तिर्भवति। एवमेव उपसर्गद्वये च प्रथम एव अवगृह्यते प्रायेण। सुयोगे परः उपसर्गः अवगृह्यते। यदा सु इत्यस्य योगः स्यात् तर्हि परः अवग्रहः भविष्यति। कथं, सुप्र अव्ये, अत्र सु इत्यस्य योगः अस्ति, तदनन्तरं प्रकारः, तर्हि प्रकार इति उपसर्गानन्तरम् अवग्रहस्य प्रवृत्तिः अत्र अभवत्। एतावता अस्माभिः इतिकरणस्य, अवग्रहस्य, उदात्तानुदात्तस्वरितस्वराणां ज्ञानं लब्धं। सम्प्रति तेषां मन्त्रे कथं प्रयोगः भवति, पदपाठे कथं तस्य प्रयोगः भवति अवग्रहादिकस्य इति अभ्यासबलात् वयं पश्यामः। तर्हि आगच्छन्तु तावत् उदाहरणानि पश्यामः। तत्र आदौ प्रथमम् उदाहरणं ऋग्वेदस्य प्रथमः एव मन्त्रः अस्ति। तत्र संहितापाठः कथं भवति एवं पदपाठः कथं भवति इति सर्वप्रथमं तु इदं पश्यतु। संहितापाठे ओम अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमं। तर्हि पदपाठस्य कथं स्यात् अत्र पश्यन्तु। अग्निम् ईळे पुरः अवग्रहः हितं यज्ञस्य देवं ऋत्विजं
होतारं रत्न अवग्रहः धातमम् इति। अत्र पश्यन्तु पदपाठे अकारः अग्निमित्यस्य यः अकारः सः अनुदात्तः, किञ्च ईळे इत्यत्र उभावपि अनुदात्तौ स्तः। पुनः पुरः अहितम् इत्यत्र अवग्रहस्य स्थापना, यतोहि पुरोहितम् अत्र सन्धि एकीभावः अभवत्, अतः अवग्रहस्य प्रवृत्तिः अत्र भविष्यति। पुनः यज्ञस्य इत्यत्र यकारः अनुदात्तः, देवम् इत्यत्र दे इति अनुदात्तः, ऋत्विजम् इत्यत्र जकारः इत्यस्य अयं स्वरितः भविष्यति। एवमेव रत्नधातमम् इत्यत्र पश्यन्तु, अत्रापि रत्नधातमम् इत्यत्र रत्नधातमम् इति मध्ये अवग्रहस्य स्थापना। ऋग्वेदस्यैव द्वितीयं मन्त्रं स्वीकुर्मः, तत्र अस्ति अग्निः पूर्वेभिर्षिभिः ईड्यो नूतनैरुतसदेवाङ् एह वक्षति इति संहितापाठः। पुनः पदपाठं पश्यन्तु, अग्निः पूर्वेभिः ऋषिभिः ईड्यः नूतनैः उत सः देवान् आ इह वक्षति। अत्र पश्यन्तु, पुनः पूर्ववत् अग्निः इत्यत्र अकारः अनुदात्तः, अत्र ऋषिभिः इत्यत्र अवग्रहस्य स्थापना। किमर्थं? यतोहि ह्रस्वन्त प्रातिपदिकम् अस्ति ऋषि, तदनन्तरं भिः इति प्रत्ययः, तर्हि अत्र अवग्रहस्य स्थापना। एवमेव इह देवान् आ इह वक्षति, अत्रापि पश्यन्तु देवाङ् इत्यस्य देवान् आ इह इति एवं रूपेण पदपाठे लिख्यते। अपरमेकम् उदाहरणं पश्यामः, ऋग्वेदस्य तृतीयं मन्त्रं स्वीकृत्य तत्र आदौ संहितापाठं पश्यामः, तदनन्तरं कथम् अस्य पदपाठप्रवृत्तिः भवति इति पश्यामः। तर्हि मन्त्रः वर्तते, अग्निना रयिमश्नवत् पोपमेव दिवे दिवे यशसं वीरवत्तमम्। अत्र पदपाठं पश्यन्तु, अग्निना रयिम् अश्नवत् पोपम् एव दिवे दिवे यशसं वीरवत्तमम्। अत्र रयिम् इत्यत्र रकारः पुनः अनुदात्तः अभवत्, तथैव प्रत्ययसंज्ञकान् अनुदात्तान् पश्यन्तु, अश्नवत् इति इत्यत्र अकारः नकारः वकारः इति एते सर्वेपि अनुदात्ताः। पुनः पोपम् इत्यत्र पकारोत्तरवर्ती मकारः वर्तते, अस्य स्वरितसंज्ञा अभवत्। एव दिवे दिवे, अत्र दिवे दिवे इत्यत्र अवग्रहः मध्ये। एवमेव वीरवत्तमम्, अत्रापि तमप् तरप् इत्यस्य योगे अवग्रह विधेयः, अतः अत्रापि अवग्रहस्य प्रवृत्तिः अभवत्। वीरवत् तमम् इत्यत्र मध्ये अवग्रहः। ऋग्वेदस्य पञ्चमं मन्त्रं पश्यामः, तत्र संहितापाठः कथं प्रवर्तते, अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमत् इति। अस्य मन्त्रस्य पदपाठः कथं प्रवर्तेत् इति पश्यामः। अग्निः होता कविक्रतुः सत्यः चित्रश्रवतमः देवः देवेभिः आगमत्। अत्र पश्यन्तु, कविक्रतुः इत्यत्र मध्ये अवग्रहः अत्र दृश्यते। अत्र कविक्रतुः इत्यत्र मध्ये अवग्रहः कथं? यतोहि अत्र समस्तपदम् अस्ति, कविः क्रतुः समासः अभवत्, अतः मध्ये अवग्रहः। एवमेव चित्रश्रवः तमः, अत्र पश्यन्तु मध्ये अवग्रहस्य स्थितिः दृश्यते। कथम् अवग्रहस्य स्थितिः दृश्यते? यतोहि ततः अनन्तरं तमप् इत्यस्य प्रयोगः, तमप् इत्यस्य प्रयोगः अस्ति, अतः अत्र अवग्रहस्य प्रवृत्तिः। अपरमेकम् उदाहरणं स्वीकुर्मः। इदम् उदाहरणं दशममण्डलस्य वर्तते। मन्त्रः वर्तते, सं समिद्युवसे वृषन्नग्ने विश्वान्यर्य आ इळस्पदे समिध्यसे सनो वसून्याभर। अयं तु संहितापाठः। पदपाठं पश्यन्तु, पदपाठे वर्तते, संस इत् युवसे वृषन् अग्ने विश्वानि अर्यः आ इळः पदे सम इध्यसे सह नः वसूनि आ भर। अत्र
सं स इत्यत्र उपसर्गयोगे अवग्रहः संस इत्यत्र पश्यन्तु। पुनः युवसे इत्यत्र एते सर्वेपि शब्दाः वर्णाः अनुदात्तस्वरयुक्ताः सन्ति। तदनन्तरम् अत्रापि द्वितीयपङ्क्तौ पश्यन्तु इध्यसे, अत्र इकारः अयमपि अनुदात्तः, यकारः से एते त्रयोपि अनुदात्ताः सन्ति। एवमेव इत्थम् अस्य प्रचयसंज्ञा भवति। अतः परम् अग्रिमं मन्त्रं पश्यामः। अग्रिमः मन्त्रः बहु प्रसिद्धः मन्त्रः अस्ति। समानी वा आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वः सुसहासति इति संहितापाठः। पदपाठं पश्यन्तु। समानी वः आकूतिः समाना हृदयानि वः समानम् अस्तु वः मनः यथा वः सुसः असति। अत्र आकूतिः आसमन्तात् आ इति उपसर्गस्य योगे अवग्रहस्य स्थापना भवति, अतः अत्र अवग्रहः स्थापितः अस्ति। एवमेव सुसः इत्यत्रापि सु इत्यस्य योगे अवग्रहस्य स्थापना भवति, अतः अत्रापि सुसः इति उभयोः सुसकारयोर्मध्ये अवग्रहः स्थापितः अस्ति। अपरं मन्त्रं पश्यामः। अयमपि मन्त्रः दशममण्डलस्य वर्तते। तस्य संहितापाठः कथं प्रवर्तते। अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुतपोषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते इति। अयं मन्त्रः देव्यथर्वशीर्षेऽपि अस्माभिः पठ्यते एव। अस्य पदपाठमेकवारं पश्यन्तु। अहं सोमम् आहनसं बिभर्मि अहं त्वष्टारम् उत पूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते। अत्र सोममाहनसमिति संहितापाठः। तर्हि पदपाठे विग्रहं कृत्वा सोम आहनसम्, एवमेव सुप्राव्ये इत्यत्र मध्ये अवग्रहः दृश्यते। तत्र सुयोगे अयम् अवग्रहः उपस्थापितः, सोऽपि अवग्रहः परे उपस्थापितः इति अस्माभिः पूर्वं सूत्रम् अधीतम् अस्मिन् विषये। अपरं मन्त्रं स्वीकुर्मः। अयमपि दशममण्डलस्य 25-100-सूक्तस्य वर्तते। देव्यथर्वशीर्षे अस्यापि पाठः क्रियत एव अस्माभिः। मन्त्रः अस्ति अहं राष्ट्री संगमनी वसूनां चिकितुषी प्रथमा यज्ञयानां तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रा भूर्यावेशयन्तीम्। अत्र पदपाठः कथं प्रवर्तते अत्र पश्यन्तु। अहं राष्ट्रीं संगमनी वसूनाम्, अत्र पश्यतु संगमनी इत्यत्र सम् इति उपसर्गः, अतः अत्रापि अवग्रहस्य प्रवृत्तिः। पुनः वसूनां चिकितुषीं प्रथमा यज्ञयानां तां मा देवाः वि व्यदधुः। अत्र क्षयप्रसन्धिः भवति, क्षयप्रसन्धिविग्रहं कृत्वा पदपाठे प्रयुज्यते, अतः वि अदधुः व्यदधुः। एवमेव पुरुत्रा, पुरुत्रा इत्यत्र अवग्रहस्य स्थितिः अत्र। एवमेव भूरिस्थात्रा, अत्रापि भूरिस्था इति मध्ये अवग्रहस्य स्थितिः। भूरि आवेशयन्तीम्, आवेशयन्ति अत्रापि अवग्रहस्य स्थितिः। किमर्थं? यतोहि ततः प्राक् उपसर्गः, उपसर्गयोगे अवग्रहस्य स्थितिः भवति। अपरमेकं मन्त्रं स्वीकुर्मः। अयमपि दशममण्डलात् एव वर्तते। मन्त्रः अस्ति मयासो अन्नमत्ति यो विपश्यति यः प्राणीति यः ईं शृणोत्युक्तम् अमन्तवो मां त उपक्षियन्ति श्रुधि श्रुत श्रद्धिवन्ते वदामि। अत्र पदपाठं पश्यन्तु। मया सह अन्नम् अत्ति यः विपश्यति, अत्रापि क्रिया उपसर्गयोः योगे अवग्रहस्य प्रसक्तिः। पुनः यः प्राणीति यः ईं शृणोति उक्तम् अमन्तवः मां ते उपक्षियन्ति श्रुधि श्रुत श्रद्धिवं ते वदामि, अत्रापि अवग्रहस्य प्रवृत्तिः। अपरमेकं मन्त्रं पश्यतु। अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः
यं कामये तं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम्। दशममण्डलस्य अयमपि 25-100 देवीसूक्तस्य इति। अस्य पदपाठं पश्यन्तु। अहम् एव स्वयम् इदं वदामि जुष्टं देवेभिः उत मानुषेभिः यं कामये तं तम् उग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम्। अत्र सु इत्यस्य योगे पुनः अवग्रहस्य स्थापना सुमेधाम् इत्यस्मिन् पदे। पुनः एकमपरम् उदाहरणं तस्मादेव देवीसूक्तात् स्वीक्रियते। मन्त्रः अस्ति अहं सुवे पितरमस्य मूर्धन् मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वोतामूं द्यां वर्ष्मणोपस्पृशामि। अत्र पदपाठं पश्यन्तु। अहं सुवे पितरम् अस्य पदपाठे पश्यन्तु। पुनः सन्धिविग्रहः क्रियते। पितरमस्य संहितापाठे आसीत्, अत्र पितरम् अस्य इति। मूर्धन् मम योनिः अप्सु अन्तः अन्तरिति। अप्सुः अन्तरिति अत्र किम् आसीत्? अप्स्वन्तः। तर्हि क्षैप्रसन्धिः अत्र अभवत्। सन्धिविग्रहं कृत्वा अप्सु अन्तरिति। समुद्रे ततः वि तिष्ठे भुवना अनु विश्वा उत अमूं द्यां वर्ष्मणा उपस्पृशामि। अपरं मन्त्रं पश्यन्तु। पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानो यदन्नेनातिरोहति इति ऋग्वेदस्य दशममण्डलस्य अयं मन्त्रः। अस्य पदपाठं पश्यन्तु। पुरुषः एव इदम्, एवेदम् इत्र सन्धिः प्रश्लिष्टसन्धिः, एव इदम् इति प्रश्लिष्टसन्धिः। सर्वं यत् भूतं यत् च, यच्च इत्यत्र पुनः सन्धिविग्रहं कृत्वा अत्र पदपाठे स्थाप्यते। यत् च भव्यम् उत अमृत। पुनः अत्रापि पश्यन्तु। उतामृतत्वम् इति आसीत् खलु संहितापाठे, अत्र पदपाठे पश्यन्तु। उत अमृतत्वस्य ईशानः यत् अन्नेन अतिरोहति। अतिरोहति अत्रापि अवग्रहस्य स्थितिः भविष्यति, यतोहि अति इति उपसर्गस्य प्रयोगे। एकम् उदाहरणं पुनः स्वीकुर्मः। ऋग्वेदस्यैव दशममण्डलस्य पुरुषसूक्तात् अयं मन्त्रः वर्तते। त्रिपादूर्ध्व उदैत्पूरुषः पादोस्येहा भवत् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि। अत्र पदपाठं पश्यन्तु। त्रिपात् अत्र अवग्रहस्य स्थितिः। ऊर्ध्वः उत् ऐत् पुरुषः पादः अस्य, अत्र अवग्रहस्य स्थितिः, यतोहि पुरुरूपसन्धिः। पुरुरूपसन्धिः अनभिहितसन्धिः भवति चेत् पुनः अवग्रहस्य स्थापना भवति। अत्र विग्रहं कृत्वा स्थाप्यते चेत् पादः अस्य, इह अभवत्, पादस्येह अभवत् आसीत् खलु। तर्हि अत्र अस्य इह इति विग्रहः पदपाठे स्वीक्रियते। एवं पुनरिति ततः विश्वं वि अक्रामत् शासनानशने इति अभि। अपरं मन्त्रं पश्यन्तु। नाभ्यायासीदन्तरिक्षं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकान् अकल्पयन्। अत्र पदपाठं पश्यन्तु। नाभ्याः आसीत् अन्तरिक्षं शीर्ष्णः द्यौः सम् अवर्तत पद्भ्यां भूमिः दिशः श्रोत्रात् तथा लोकान् अकल्पयन्। अत्र अवग्रहस्य स्थितिः किमर्थं? यतोहि भ्याम् इति प्रत्ययस्य प्रयोगः, तर्हि अवग्रहस्य स्थितिः अत्रापि भविष्यति। अयि भो छात्राः, एतावता भवद्भिः अवग्रहस्य विधानं कथं भवति, कुत्र भवति इत्यस्य ज्ञानं कृतं। किञ्च प्रयोगः अपि दृष्टः भवता विविधैः उदाहरणैः। तेषु उदाहरणेषु विविधाः मन्त्राः अस्माभिः स्वीकृताः। तत्र मुख्यतया दशममण्डलात् देवीसूक्तात् अथ च पुरुषसूक्तात् ते मन्त्राः आसन्। तेषु मन्त्रेषु कथं संहितापाठः भवति, कथं च पदपाठः भवति, कुत्र उदात्तानुदात्तस्वरितानां प्रवृत्तिः, कुत्र च अवग्रहस्य प्रवृत्तिः इति अस्य अभ्यासः अपि भवता अकारि। न केवलम् अस्मिन् अध्याये, अपि तु इतः प्राक् यः अध्यायः अस्माभिः पठितः तस्मिन् अध्यायेपि स्वराणां
ये भेदाः उदात्तानुदात्तस्वरित इति रूपात्मकाः तेषां विषये अथ च कुत्र कुत्र इति करणस्य प्रवृत्तिः इति एतत् सर्वं भवता ज्ञानं लब्धं। मन्ये अनेन स्वरविषये अथ च पदपाठसंहितापाठविषये भवतां ज्ञानं सुपुष्टं स्यात् इति धन्यवादः।